नीलाद्रिनाथं पुरुषोत्तमाख्यं भव्यं महामन्दिरकन्दरस्थं प्रातः स्मरामि अविशालनेत्रं भक्त्या जगन्नाथमनाथनाथं यात्राप्रियं तं बहुभोगवन्तं सुगीतनृत्यादिकलानुरक्तं प्रातः स्मरामि अगणेशरूपं भक्त्या जगन्नाथमकल्पनीयम् रथस्थितं वामननामधेयं सूर्यस्वरूपं चतुरात्मरूपं प्रातः स्मरामि इह कृपासमुद्रं भक्त्या जगन्नाथमपाणिपादं तं स्वर्णभूषं तमेव च महाप्रसादे न हि जाति वेद प्रातः स्मरामि इह तदारु ब्रह्म भक्त्या जगन्नाथमुमे स्वरूपम् सदा जनालि गणभावमूर्तिं विभिन्नदेव अदितवेशवन्तं प्रातः स्मरामि हतकालिकाख्यं भक्त्या जगन्नाथमचिन्त्यरूपम् इति श्री गौरकुमार नाम विरचित प्रातःस्मरण जगन्नाथ स्तोत्रम्।